श्रीकुबेरस्तोत्रम्। ध्यानम्। आवाहयामि देवत्व मिहायाहि कृपां कुरु। कोशं वर्धय नित्यं त्वं परीक्ष सुरेश्वर। प्रार्थनाधनाध्यक्षाय देवाय नरयानोपवेशिने। नमस्ते राजराजाय कुबेराय महात्मने। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे। श्रीकुबेराय नमः। ध्यानं समर्पयामि। देव्युवाच। धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच। शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि। शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः। सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातः काले पठेद्यस्तु मन्त्रजापपुरःसरं। सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे। षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु स शिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेत् धनदां शुभे। शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति। तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच। धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच। शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि। शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः। सर्वसिद्धियुतो भूत्वा। विचरेद्भैरवो यथा। प्रातः काले पठेद्यस्तु मन्त्रजापपुरःसरं सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु सशिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेद्धनदां शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी न हि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातः काले पठेद्यस्तु मन्त्रजापपुरःसरं सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु सशिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेद्धनदां शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते। कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातः काले पठेद्यस्तु मन्त्रजापपुरःसरं सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु सशिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेद्धनदां शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातः काले पठेद्यस्तु मन्त्रजापपुरःसरं सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु सशिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेद्धनदां शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं, श्रीबीजं मे मुखं पातु, रकारं हृदि मेऽवतु, तिकारं पातु जठरं, प्रिकारं पृष्ठतोऽवतु, येकारं जङ्घयोर्युग्मे, स्वाकारं पादयोर्युगे, शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत् कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातः काले पठेद्यस्तु मन्त्रजापपुरःसरं सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु सशिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेत् धनदां शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेरऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु, ह्रीं बीजं मे ललाटकं, श्रीबीजं मे मुखं पातु, रकारं हृदि मेऽवतु, तिकारं पातु जठरं, प्रिकारं पृष्ठतोऽवतु, येकारं जङ्घयोर्युग्मे, स्वाकारं पादयोर्युगे, शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत् कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातः काले पठेद्यस्तु मन्त्रजापपुरःसरं सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु सशिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेत् धनदां शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेऽवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि। शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः। सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातःकाले पठेद्यस्तु मन्त्रजापपुरःसरं। सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे। षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु स शिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेत् धनदां शुभे। शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति। तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेऽवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि। शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः। सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातःकाले पठेद्यस्तु मन्त्रजापपुरःसरं। सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे। षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु स शिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेत् धनदां शुभे। शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति। तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि। शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी न हि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः। सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातःकाले पठेद्यस्तु मन्त्रजापपुरःसरं। सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे। षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु स शिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेद्धनदां शुभे। शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति। तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। देव्युवाच धनदाया महाविद्या कथिता न प्रकाशिता। इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितं। शिव उवाच शृणु देवि प्रवक्ष्यामि कवचं मन्त्रविग्रहं। सारासारतरं देवी कवचं मन्मुखोदितं। धनदा कवचस्यास्य कुबेर ऋषिरेरितः। पङ्क्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। धं बीजं मे शिरः पातु ह्रीं बीजं मे ललाटकं। श्रीबीजं मे मुखं पातु रकारं हृदि मेवतु। तिकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं जङ्घयोर्युग्मे स्वाकारं पादयोर्युगे। शीर्षादिपादपर्यन्तं हाकारं सर्वतोऽवतु। इत्येतत्कथितं कान्ते कवचं सर्वसिद्धिदं। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेद्यदि। शतवर्षसहस्राणां पूजायाः फलमाप्नुयात्। गुरुपूजां विना देवी न हि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं प्रपठेत्ततः। सर्वसिद्धियुतो भूत्वा विचरेद्भैरवो यथा। प्रातःकाले पठेद्यस्तु मन्त्रजापपुरःसरं। सोऽभिष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजाकाले पठेद्यस्तु देवीं ध्यात्वा हृदम्बुजे। षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्या विचारणा। सायंकाले पठेद्यस्तु स शिवो नात्र संशयः। भूर्जे विलिख्य गुटिकां स्वर्णस्थां धारयेद्यदि। पुरुषो दक्षिणे बाहौ योषिद्वामभुजे तथा। मा सर्वसिद्धियुते भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेत् धनदां शुभे। शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि अत्रैव गच्छति। तत्रैव स महादेवी सम्पूज्यो नात्र संशयः। श्रीकुबेरस्तोत्रं श्रीकुबेरार्पणमस्तु। ॐ श्री यक्षराजाय नमः। ॐ श्री कुबेराय नमः।